ॐ श्री गणेशाय नमः। अथ श्री आदित्यकवचं विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुती पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं सुलाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुती पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सृक्किणी। ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः। पादौ ब्रह्मः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कश्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं। सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम्। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं। तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तवन् पठन्नाम यस्सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सृक्किणी। ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः। पादौ ब्रह्मः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कश्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा। सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन्नाम यस्सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं। ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कश्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं। सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम्। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं। तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा। गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सृक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः। पादौ ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कश्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं। सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम्। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ बृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं कश्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तवन् पठन् नाम यस्सूर्यकवचं सदा गृह्णी पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु। सविता पातु सृक्किणी। ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां पतिः। पादौ ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कश्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं। सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम्। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयं। तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तवन् पठन्नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुती पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताशु नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु सृक्किणी। ऊरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्ताण्डो गलं पातु त्विषां पतिः। पादौ ब्रन्धः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं कश्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं। सत्त्वप्रधानं शूलाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकम्। मुनिमध्यापयामास। प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्।